श्रीमद्वाल्मीकि रामायणम् आरण्यकाण्डम् 41 सर्गः। आज्ञप्तः रावणेन युक्तं प्रतिकूलं च राजवत् अब्रवीत् परुषं वाक्यं निःशङ्कः राक्षसाधिपं केन अयम् उपदिष्टः ते विनाशः पापकर्मणा स पुत्रस्य स राजस्य स अमात्यस्य निशाचर कः त्वया सुखिना राजन् अभिनन्दति पापकृत् केन इदमुपदिष्टं ते मृत्युद्वारम् उपायतः शत्रवः तव सुव्यक्तं हीनव वीर्या निशाचर इच्छन्ति त्वां विनश्यन्तम् उपरुद्धं बलीयसा केन इदमुपदिष्टं ते क्षुद्रेण अहितबुद्धिना यः त्वाम् इच्छति नश्यन्तं स्वकृतेन निशाचर वद्याः खलु न वद्यन्ते सचिवाः तव रावण ये त्वाम् उत्पथम् आरूढं न निगृह्णन्ति सर्वशः अमाते हि कामवृत्तः हि राजा कापतमाश्रितः निग्राह्यः सर्वथा सद्भिः स निग्रह्यः न गृह्यसे धर्मम् अर्थं च कामं च यशश्च जयताम्बर स्वामी प्रसादात् सचिवाः प्राप्नुवन्ति निशाचर विपर्यये तु तत्सर्वं व्यर्थं भवति रावण व्यसनं स्वामी वैगुण्यात् प्राप्नुवन्ति इतरे जनाः राजमूलः हि धर्मश्च यशश्च जयताम्बर तस्मात् सर्व अवस्थासु रक्षितव्या नराधिपाः राज्यं पालयितुं शक्यं न तीक्ष्णेन निशाचर न च अतिप्रतिकूलेन न अवनीतेन राक्षस ये तीक्ष्णमन्त्राः सचिवाः भुज्यन्ते सकतेन वै विषमेषु रताः शीघ्रं मन्दसारथयः यथा बहवः साधवः लोके युक्तधर्मम् अनुष्ठिताः परेषाम् अपराधेन विनष्टाः स परिच्छदाः स्वामिना प्रतिकूलेन प्रजाः तीक्ष्णेन रावणा रक्ष्यमाणा न वर्धन्ते मेषा गोमायुना यथा अवश्यं विनशिष्यन्ति सर्वे रावणराक्षसाः येषां त्वं कर्कशः राजा दुर्बुद्धिः अजितेन्द्रियः तदिदं काकताळीयं घोरमासादितं मया अत्र त्वं शोचनीयः असि स सैन्यः विनशिष्यसि मां निहत्य तो रामः असौ अचिरात् त्वां वदिष्यति अनेन कृत्यो अस्मि म्रिये च अपि अरिणा हतः दर्शनादेव रामस्य हतं माम् अवधारय आत्मानं च हतं विद्धि कृत्वा सीतां सबान्धवम् आनयिष्यसि चेत् सीताम् आश्रमात् सहितः मया नैव त्वम् अपि न अहं वै नैव लङ्का न राक्षसाः निवार्यमाणः तो मया हितैषिणा न मृष्यसे वाक्यमिदं निशाचर परेतकल्पा हि गत आयुषः नराः हितं न गृह्णन्ति सुहृद्भिः ईरितम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये आरण्यकाण्डे 41 सर्गः। सीतारामाभ्यां नमः। 42 सर्गः। एवमुक्त्वा तु परुषं मारीचः रावणं ततः गच्छाव इति अब्रवीत् दीनः भयात् रात्रिंश्चरप्रभोः दृष्टाश्च अहं पुनः तेन शरश्चाप असि दारिणा मद्वद उद्यतशस्त्रेण निगतं जीवितं च मे न हि रामं पराक्रम्य जीवन् प्रतिनिवर्तते वर्तते प्रतिरूपः असौ यमदण्डहतस्य ते किं नो कर्तुं मया शक्यम् एवं त्वयि दुरात्मनि एष गच्छामि अहं तात स्वस्तिते अस्तु निशाचर प्रहृष्टः तु अभवत् तेन वचनेन स राक्षसः परिष्वज्य सुसंश्लिष्टम् इदं वचनम् अब्रवीत् एतत् शौठीर्ययुक्तं ते मच्छन्दवशवर्तिनः इदानीम् असि मारीचः पूर्वमन्यः हि राक्षसः आरुह्यताम् अयं शीघ्रं खगः रत्नविभूषितः मया सह रथः युक्तः पिशाचवदनैः करैः प्रलोभयित्वा वैदेहीं यथा इष्टं गन्तुमर्हसि तां शून्ये प्रसवं सीताम् आनयिष्यामि मैथिली ततस्तथा इति उवाच एनं रावणं ताटकासुतः ततो रावणमारीचौ विमानम् इव तं रथम् आरुह्य आययतुः शीघ्रं तस्मादाश्रममण्डलात् तथैव तत्र पश्यन्तौ पत्तनानि वनानि च गिरिंश्च सरितः सर्वाः राष्ट्राणि नगराणि च
समेत दण्डकारण्यं राघवस्य आश्रमं ततः ददर्श सह मारीचः रावणः राक्षसाधिपः अवतीर्य रथात् तस्मात् ततः काञ्चनभूषणात् हस्ते गृहीत्वा मारीचं रावणः वाक्यमब्रवीत् एतद् रामाश्रमपदं दृश्यते कदलीवृतं क्रियतां तत्सखे शीघ्रं यदर्थं वयमागताः स रावणवचः श्रुत्वा मारीचः राक्षसः तदा मृगः भूत्वा आश्रमद्वारी रामस्य विचचारः स तु रूपं समास्थाय महत् अद्भुतदर्शनं मणिप्रवरशृङ्गाग्रः सितासितमुखाकृतिः रक्तपद्म उत्पलमुखः इन्द्रनीलोत्पलश्रवाः किञ्चित् अभ्युन्नतग्रीव इन्द्रनीलनिभ उदरः मधुकनिभपार्श्वश्च कञ्च किञ्जल्कसन्निभः वैडूर्यशङ्काशकुरः तनुजङ्गः सुसंहतः इन्द्रायुध सवर्णेन पुच्छेन ऊर्ध्वं विराजितः मनोहरस्निग्धवर्णः रत्नैः नानाविधैर्वृतः क्षणेन राक्षसः जातः मृगः परमशोभनः वनं प्रज्वलयन् रम्यं रामाश्रमपदं च तत् मनोहरं दर्शनीयं रूपं कृत्वा स राक्षसः प्रलोभनार्थं वैदेह्याः नानाधातु विचित्रितं विचरन् गच्छते सम्यक् शाद्वलानि समन्ततः रौप्यैः बिन्दुशतैः चित्रं भूत्वा च प्रियदर्शनः विटपीनां किसलयान् भक्ष्यन् विचचारः कदलीग्रहकं गत्वा कर्णिकारान् इतस्ततः समाश्रयन् मन्दगतिं सीतां सन्दर्शयन् ततः राजीवचित्रपृष्ठः स विरराजमहामृगः रामाश्रमपदाभ्यासे विचचार यथा सुखं पुनर्गत्वा निवृत्तश्च विचचारमृगोत्तमः गत्वा मुहूर्तं त्वरया पुनः प्रतिनिवर्तते विक्रीडंश्च क्वचित् भूमौ पुनरेव निषीदति आश्रमद्वारमागम्य मृगयूतानि गच्छति मृगयूतैः अनुगतः पुनरेव निवर्तते सीतादर्शनमाकाङ्क्षन् राक्षसः मृगतां गतः परिभ्रमति चित्राणि मण्डलानि विनिष्पतन् समुद्वीच्य स सर्वे तं मृगाः ये अन्ये वनेचराः उपगम्य समाग्राय विद्रवन्ति दिशो दश राक्षसः सोऽपि तान् वन्यान् मृगान् मृगवधे रतः प्रच्छादनार्थं भावस्य न भक्ष्यति संस्पृशन् तस्मिन्नेव ततः काले वैदेही शुभलोचना कुसुम अपचये व्यग्रापादपान् अत्यवर्तत कर्णिकारान् अशोकांश्च चूतांश्च मदिरेक्षणा कुसुमानि अपचिन्वन्ति चचार रुचिर आनना अनर्ह वनवासस्य सातं रत्नमयं मृगं मुक्तामणिविचित्र अङ्गं ददर्श परम अङ्गना तं वै रुचिरदन्तोष्ठं रूप्य दातु तनूरुहं विस्मय उत्फुल्लनयना सस्नेहं समुदैक्षत स च तां रामदयितां पश्यन् मायामयः मृगः विचचार ततस्तत्र दीपयन्निव तद्वनम् अदृष्टपूर्वं दृष्ट्वा तं नानारत्नमयं मृगं विस्मयं परमं सीता जगाम जनकात्मजा इतिहासे श्रीमद् रामायणे वाल्मीकिये आदिकाव्यारण्यकाण्डे 24 सर्गः सीतारामाभ्यां नमः 43 सर्गः सातं सम्प्रेक्ष्य शुश्रोणि कुसुमानि विचिन्वति हेमराजदवर्णाभ्यां पार्श्वाभ्याम् उपशोभितं प्रकृष्टा च अनवद्याङ्गी मृष्टहाटकवर्णिनी भर्तारमपि चक्रन्द लक्ष्मणं चैव स आयुधम् आहूय च पुनः तं मृगं साधु वीक्षते आगच्छ शीघ्रं वै आर्यपुत्र सह अनुज तौ आहूतौ नरव्याघ्रौ वैदेह्य रामलक्ष्मणौ वीक्षमाणौ तु तं देशं तदा ददर्शतुः मृगम् शङ्कमानस्तु तं दृष्ट्वा लक्ष्मणः वाक्यमब्रवीत् तमेव येनम् अहं मन्ये मारीचं राक्षसं मृगं चरन्तः मृगयां हृष्टाः पापेन उपाधिना वने अनेन निगता राम राजानः कामरूपिणा अस्य मायाविदः मायामृगरूपम् इदं कृतं भानुमत्पुरुषव्याघ्र गन्धर्वपुरसन्निभं मृगः हि एवं विदः रत्नविचित्रः नास्ति राघव जगत्यां जगतीनाथ माया एषा हि न संशयः
एवं ब्रुवाणं काकुत्स्थं प्रतिवार्य शुचिस्मिता उवाच सीता संहृष्टा छद्मना कृतचेतना आर्यपुत्राभिरामोऽसौ मृगः हरति मे मनः आनय येनं महाबाहो क्रीडार्थं न भविष्यति इह आश्रमपदे अस्माकं भगवः पुण्यदर्शनाः मृगाः चरन्ति सहिताः चमराः स्मराः तथा वृक्षाः पृषतसङ्गाश्च वानराः किन्नरास्तथा विहरन्ति महाबाहो रूपश्रेष्ठा महाबलाः न च अन्यः सदृशः राजन् दृष्टः पूर्वं मृगो मया तेजसा क्षमया दीप्त्या यथा अयं मृगसत्तमः नानावर्णविचित्राङ्गः रत्नभूतः मम अग्रतः द्योतयन् वनमभ्यग्रं शोभते शशिसन्निभः अहो रूपम् अहो लक्ष्मीः स्वरसम्पच्छ शोभना मृगः अद्भुतः विचित्राङ्गः हृदयं हरतीव मे यदि ग्रहणम् अभ्येति जीवन्येव मृगः तव आश्चर्यभूतं भवति विस्मयं जनयिष्यति समाप्तवनवासानां राज्यस्थानां च नः पुनः अन्तःपुरे विभूषार्थः मृग एष भविष्यति भरतस्य आर्यपुत्रस्य श्वश्रूणां मम च प्रभो मृगरूपम् इदं दिव्यं विस्मयं जनयिष्यति जीवन्न यदि ते अभ्येति ग्रहणं मृगसत्तमः अजिनं नरशार्दूलरुचिरं तु भविष्यति निगतस्य अस्य सत्त्वस्य जाम्बूनदमयत्वचि षष्पभृस्यां विनीतायाम् इच्छामि अहम् उपासितुं कामवृत्तम् इदं रौद्रं स्त्रीणाम् असदृशं मतं वपुषा तु अस्य सत्त्वस्य विस्मयः जनितो मम तेन काञ्चन रोम्नातो मणिप्रवरशृङ्गिणा तरुण आदित्यवर्णेन नक्षत्रपथवर्चसा बभूव राघवस्यापि मनः विस्मयागतम् इति सीतावच श्रुत्वा दृष्ट्वा च मृगम् अद्भुतं लोभितः तेन रूपेण सीतया च प्रचोदितः उवाच राघवः हृष्टः भ्रातरं लक्ष्मणं वचः पश्य लक्ष्मण वैदेह्याः स्पृहाम् उल्लसिताम् इमां रूपश्रेष्ठतया हि एषः मृगः अद्य न भविष्यति न वने नन्दन उद्देशे न चैत्ररथसंश्रये कुतः पृथिव्यां सौमित्रे यो अस्य कश्चित् समो मृगः प्रतिलोम अनुलोमाश्च रुचिरा रोमराजयः शोभन्ते मृगम् आश्रित्य चित्रा कनकबिन्दुभिः पश्यस्य जृम्भमाणस्य दीप्तामग्निशिखोपमां जिह्वा मुखात् निस्सरन्तीं मेघादिव शतह्रदां मसारगलु अर्कमुखः शङ्खमुक्तानिव उदरः कस्य नाम अनिरूप्यो असौ न मनः लोभयेत् मृगः कस्य रूपमिदं दृष्ट्वा जाम्बूनदमयप्रभं नानारत्नमयं दिव्यं न मनः विस्मयं व्रजेत् मांसहेतोः अपि मृगान् विहारार्थं च धन्विनः घ्नन्ति लक्ष्मणराजानः मृगयाया महावने धनानि व्यवसायेन विचीयन्ते महावने दातवः विविधाश्चापि मणिरत्नसुवर्णिनः तत्सारम् अखिलं नृणां धनं निचयवर्धनं मनसा चिन्तितं सर्वं यदा शुक्रस्य लक्ष्मण अर्थी येन अर्थकृत्येन संव्रजति अविचारयन् तम् अर्थशास्त्रज्ञाः प्राहुः अर्थ्याः सुलक्ष्मण एतस्य मृगरत्नस्य परार्घ्ये काञ्चनत्वचि उपवेक्ष्यते वैदेही मया सह सुमध्यमा न कादली न प्रियकी न प्रवेणी न चाविकी भवेदेतस्य सदृशी स्पर्शे अनेन इति मे मतिः एष चैव मृगः श्रीमान् यश्च दिव्यः नभश्चरः उभौ एतौ मृगौ दिव्यौ तारां मृगौ यदि वा अयं तथा यन्मां भवेत् वदसि लक्ष्मण माया एषा राक्षसस्य इति कर्तव्यः अस्य वधो मया एतेन हि नृशंसेन मारीचेन अकृतात्मना वने विचरता पूर्वं हिंसिता मुनिपुङ्गवाः उत्थाय बहवो अनेन मृगयायां जनाधिपाः निहताः परमेश्वासाः तस्मात् वध्यः तु अयं मृगः पुरस्तादिघवातापिः परिभूय तपस्विनः
उदरस्थः द्विजान् हन्ति स्वगर्भक अश्वतरीमिव स कदाचित् चिरात् लोभात् आससाद महामुनिम् अगस्त्यं तेजसा युक्तं भक्ष्यः तस्य बभूवः समुत्थाने च तद्रूपं कर्तुकामं समीक्ष्य तम् उत्स्मयित्वा तु भगवान् वातापिम् इदम् अब्रवीत् त्वया अविगणय्य वातापे परिभूताश्च तेजसा जीवलोके द्विजश्रेष्ठाः तस्मात् असि जरां गतः तद्रक्षः न भवेत् एव वातापिः इव लक्ष्मण मद्विदं यो अतिमन्येत धर्मनित्यं जितेन्द्रियं भवेत् हतो अयं वातापिः अगस्त्येन एव मां गतः इह त्वं भव सन्नद्धः यन्त्रितः रक्ष मैथिली अस्याम् आयत्तम् अस्माकं यत्कृत्यं रघुनन्दन अहमेनं वदिष्यामि गृहीष्यामि अथवा मुर्मृगं यावद् गच्छामि सौमित्रे मृगम् आनयितुं द्रुतं पश्य लक्ष्मणवैदेह्याः मृगत्वचीकतां स्पृहां त्वचा प्रदानया हि एष मृगो अद्य न भविष्यति अप्रमत्तेन ते भाव्यम् आश्रमस्तेन सीतया यावत् पृषतं एकेन सायकेन निहन्मि अहं हत्वा एतच्छर्म च आदाय शीघ्रमेष्यामि लक्ष्मण प्रदक्षिणेन अतिबलेन पक्षिणा जटायुषा बुद्धिमता च लक्ष्मण भव अप्रमत्तः प्रतिगृह्य मैथिली प्रतिक्षणं सर्वत एव शङ्कितः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 43 सर्गः सीतारामाभ्यां नमः। 44 सर्गः तदा तु तं समादिश्य भ्रातरं रघुनन्दनः बबन्ध असिं महातेजा जाम्बूनदमयच्छरुं ततस्त्रीविनथं चापम् आदाय आत्मविभूषणम् आबध्य च कपालौ द्वौ जगाम उदग्रविक्रमः तं वन्यराजः राजेन्द्रमापतन्तं निरीक्ष्य वै बभूव अन्तर्हितः त्रासात् पुनः सन्दर्शने अभवत् बद्ध असीः धनुराधाय प्रदुद्राव यथो मृगः तं स्म पश्यति रूपेण द्योतयन्तमिव अग्रतः अवेक्ष्य धावन्तं धनुष्पाणिः महावने अतिवृत्तम् इव उत्पातात् लोभयानं कदाचन शङ्कितं तु सम् उद्भ्रान्तम् उत्पतन्तम् इव अम्बरं दृश्यमानम् अदृश्यं च वनोद्देशेषु केषुचित् छिन्न अभ्रैः इव संवीतं शारदं चन्द्रमण्डलं मुहूर्ताद्येव ददृशे मुहुः दूरात् प्रकाशते दर्शन अदर्शनेन एव सः अपाकर्षत राघवं स दूरमाश्रमस्य अस्य मारीचः मृगतां गतः आसीत् क्रुद्धः तु काकुत्स्थः विवशः तेन मोहितः अथ अवतस्तेषु श्रान्तः छायाम् आश्रित्य शाद्वरे स तम् उन्मादयामास मृगरूपः निशाचरः मृगैः परिवृतः अथ अन्यैः दूरात् प्रत्यदृश्यत गृहीतु कामं दृष्ट्वा तं पुनरेव अभ्यधावत तत्क्षणादेव सन्त्रासात् पुनः अन्तर्हितः अभवत् पुनरेव ततो दूरात् वृक्षकण्ठात् विनिसृतः दृष्ट्वा रामः महातेजाः तं हन्तुं कृतनिश्चयः भूयः तु शरमुद्धृत्य कुपितः तत्र राघवः सूर्यरश्मिप्रतीकाशं ज्वलन्तम् अरिमर्दनम् सन्धाय सुदृढे चापे विकृष्य बलवद्बली तमेव मृगमुद्दिश्य श्वसन्तम् इव पन्नगं मुमोच ज्वलितं दीप्तम् अस्त्रं ब्रह्म विनिर्मितं शरीरं मृगरूपस्य विनिर्विद्य शरोत्तमः मारीचस्य एव हृदयं बिभेद अशनसन्निभः ताळमात्रम् अत उत्प्लुत्य न्यपतत् स वृषातुरः व्यनदद्भैरवं नादं धरण्यामल्पजीवितः प्रियमाणस्तु मारीचः जगौतां कृत्रिमां तनुं स्मृत्वा तद्वचनं रक्षः दद्यौ केन तु लक्ष्मणम् इह प्रस्तापयेत् सीता तां शून्ये रावणो हरेत् सः प्राप्तकालमाज्ञाय चकार च ततस्वनं सदृशं राघवस्य एव हासीते
हा लक्ष्मण इति च तेन मर्मणि निर्विद्धं शरेण अनुपमेन हि मृगरूपं तु तत्यक्त्वा राक्षसं रूपमास्थितः चक्रे सुमहाकायं मारीचः जीवितं त्यजन् तं दृष्ट्वा पतितं भूमौ राक्षसं भीमदर्शनं रामः रुधिरसिक्ताङ्गं चेष्टमानं महीतले जगाम मनसा सीतां लक्ष्मणस्य वचस्मरन् मारीचस्य तु माया एषा पूर्वोक्तं लक्ष्मणेन तु तथा हि अभवत् च अद्य मारीचः अयं मया हतः हासीते लक्ष्मण इति एवम् आकृष्य तु महास्वनं ममार राक्षसः सो अयं श्रुत्वा सीता कथं भवेत् लक्ष्मणः च महाबाहुः कामवस्थां गमिष्यति इति सञ्चिन्त्य धर्मात्मा रामः कृष्टतनूरुहः तत्र रामं भयं तीव्रमाविवेश विषादजं राक्षसं मृगरूपं तं हत्वा श्रुत्वा च तत्स्वनं निगत्य पृषतं च अन्यं मांसमादाय राघवः त्वरमाणः जनस्थानं संसार अभिमुखं तदा इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 44 सर्गः सीतारामाभ्यां नमः 45 सर्गः आर्तस्वरं तु तं भर्तुः विज्ञाय सदृशं वने उवाच लक्ष्मणं सीता गच्छ जानीहि राघवं न हि मे जीवितं स्थाने हृदयं त्वा अवतिष्ठते क्रोशतः परम आर्तस्य श्रुतः शब्दो मया वृषम् आक्रन्दमानं तु वने भ्रातरं त्रातुमर्हसि तं क्षिप्रम् अभिधाव त्वं भ्रातरं शरणयेशिनं रक्षसां वशमापन्नं सिंहानामिव गोवृषं न जगाम तथा उक्तस्तु भ्रातुः आज्ञाय शासनं तमुवाच तत्र क्षुभिदा जनकात्मजा सौमित्रे मित्ररूपेण भ्रातुः त्वम् असि शत्रुवत् यः त्वम् अस्याम् अवस्थायां भ्रातरं न अभिपद्यसे इच्छसि त्वं विनश्यन्तं रामं लक्ष्मणमत्कृते लोभातो मत्कृते नूनं न अनुगच्छसि राघवं व्यसनं ते प्रियं मन्ये स्नेहः भ्रातरि न अस्ति ते तेन तिष्ठसि विश्रब्धं तम् अपश्यन् महाद्युतिं किं हि संशयमापन्ने तस्मिन् इह मया भवेत् कर्तव्यमिह तिष्ठन्त्यां यत् प्रधानः त्वम् आगतः एवं ब्रुवाणं वैदेहीं बाष्पशोकसमन्विताम् अब्रवीत् लक्ष्मणः तत्रस्तां सीतां मृगवधूमिव पन्नग असुरगन्धर्व पन्नग असुरगन्धर्व देवदानव राक्षसैः अशक्यः तव वैदेही भर्ता जेतुं न संशयः देवी देवमनुष्येषु गन्धर्वेषु पतत्रिषु राक्षसेषु पिशाचेषु किन्नरेषु मृगेषु च दानवेषु च घोरेषु न स विद्येत शोभने यो रामं प्रतियुध्येत समरे वासवोपमम् अवध्यः समरे रामः नैवं त्वं वक्तुमर्हसि न त्वाम् अस्मिन् वने हातुम् उत्सहे राघवं विना अनिवार्यं बलं तस्य बलैः बलवतामपि त्रिभिः लोकैः समुदितैः स ईश्वरैः स अमरैः अपि हृदयं निर्वृतं ते अस्तु संतापः त्यज्यतां तव आगमिष्यति ते भर्ता शीघ्रं हत्वा मृगोत्तमं न स तस्य स्वरः व्यक्तं न कश्चिदपि दैवतः गन्धर्वनगरप्रख्या माया तस्य च रक्षसः न्यासभूता असि वैदेही न्यस्तामयी महात्मना रामेण त्वं वरारोहेण त्वां त्यक्तुमिह उत्सहे कृतवैराश्च कल्याणी वयम् एतैः निशाचरैः करस्य निधने देवी जनस्थानवदं प्रति राक्षसाः विविधा वाचः व्याहरन्ति महावने हिंसाविहाराः वैदेही न चिन्तयितुम् अर्हसि लक्ष्मणेन एव मुक्त्वा तु क्रुद्धा संरक्तलोचना अब्रवीत् परुषं वाक्यं लक्ष्मणं सत्यवादिनम् अनार्य अकरुणारम्भ नृशंस कुलपांसन अहं तव प्रियं मन्ये रामस्य व्यसनं महत् रामस्य व्यसनं दृष्ट्वा तेन एतानि प्रभाषसे नैव चित्रं सपत्नेषु पापं लक्ष्मण यद्भवेत् त्वद्विदेषु नृशंसेषु नित्यं प्रच्छन्नचारिषु सुदुष्टः त्वं वने रामं
एकः अनुगच्छसि मम हेतोः प्रतिच्छन्नः प्रयुक्तः भरतेन वा तन्न सिद्ध्यति सौमित्रे तवापि भरतस्य वा कथम् इन्दीवरश्यामं रामं पद्मनिवेक्षणम् उपसंश्रित्य भर्तारं कामयेयं पृथग्जनं समक्षं तव सौमित्रे प्राणान् त्यजामि असंशयं रामं विना क्षणमपि नैव जीवामि भूतले इत्युक्तः परुषं वाक्यं सीतया रोमहर्षणम् अब्रवीत् लक्ष्मणः सीतां प्राञ्जलिः सज्जितेन्द्रियः उत्तरं न उत्सहे वक्तुं दैवतं भवति मम वाक्यम् अप्रतिरूपं तु न चित्रं स्त्रीषु मैथिली स्वभावस्तु एष नारीणां येषु लोकेषु दृश्यते विमुक्तधर्माः चपलाः तीक्ष्णाः भेदकराः स्त्रियः न सखे हि ईदृशं वाक्यं वैदेही जनकात्मजे श्रोत्रयोः उरुभयोः मध्ये तप्तनाराचसन्निभम् अपशृण्वन्तु मे सर्वे साक्षिणः हि वनेचराः न्यायवादी यदा वाक्यमुक्तो अहं परुषं त्वया धिक्त्वामद्य विनश्यन्तीं यान् माम् एवं विशङ्कसे स्त्रीत्वात् दुष्टस्वभावेन गुरुवाक्ये व्यवस्थितं गच्छामि यत्र काकुस्तः स्वस्ति अस्तु वरानने रक्षन्तु त्वां विशालाक्षी समग्रा वनदेवताः निमित्तानि हि घोराणि यानि प्रादुर्भवन्ति मे अपि त्वां सह रामेण पश्येयं पुनरागतः लक्ष्मणेन एव मुक्ता तु रुदति जनकात्मजा प्रत्युवाच ततः वाक्यं तीव्रबाष्परिप्लुता गोदावरी प्रवेक्ष्यामि हीना रामेण लक्ष्मण आबन्दिष्ये अथवा त्यक्ष्ये विषमे देहात्मनः पिबामि वा विषं तीक्ष्णं प्रवेक्ष्यामि हुताशनं न तु अहं राघवात् अन्यं कदापि पुरुषं स्पृशे इति लक्ष्मणमाश्रित्य सीता शोकसमन्विता पाणिभ्यां रुदति दुःखात् उदरं प्रजगानः तामार्तरूपामिव नारुदन्तीं सौमित्रिः आलोक्य विशालनेत्रा आश्वासयामास न चैव भर्तुः तं भ्रातरं किञ्चित् उवाच सीता ततस्तु सीतामभिवाद्य लक्ष्मणः कृत अञ्जलिः किञ्चिदभिप्रणम्य अवेक्षमाणः बहुशः स मैथिलीं जगाम रामस्य समीपम् आत्मवान् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 45 सर्गः सीतारामाभ्यां नमः 44 सर्गः तया परशमुक्तस्तु कुपितः राघवानुजः स विकाङ्क्षन् भृशं रामं प्रतस्ते न चिरात् इव तदा आसाद्य दशग्रीवः क्षिप्रम् अन्तरम् आस्थितः अभिचक्राम वैदेहीं परिव्राजकरूपदृक् श्लक्ष्णकाषाय संवीतः शिखि छत्री उपानहि वामे च अंसे अवसज्य अथ शुभे यष्टिकमण्डलो परिव्राजकरूपेण वैदेहीम् अन्ववर्तत ताम् आससाद अतिबलः भ्रातृभ्यां रहितां वने रहितां सूर्यचन्द्राभ्यां सन्ध्यामिव महत्तमः तामपश्यत् तदो बालां राजपुत्रीं यशस्विनीं रोहिणीं शशिनाहीनां ग्रहवत् बृषदारुणः तम् उग्रं पापकर्माणं जनस्थानगता द्रुमाः सन्दृश्य न प्रकम्पन्ते न प्रवाति च मारुतः शीघ्रस्रोताश्च तं दृष्ट्वा वीक्षन्तं रक्तलोचनं स्थिमितं गन्तुमारेभे भयात् गोदावरी नदी रामस्य तु अन्तरं प्रेप्सुः दशग्रीवः तदन्तरे उपतस्ते च वैदेहीं भिक्षुरूपेण रावणः भव्यरूपेण भर्तारम् अनुशोचतीम् अभ्यवर्तत वैदेहीं चित्रामिव शनैश्चरः सहसा भव्यरूपेण तृणैः कूपैव आवृतः अतिष्ठत् प्रेक्ष्य वैदेहीं रामपत्नीं यशस्विनीं तिष्ठन् सम्प्रेक्ष्य स तदा पत्नीं रामस्य रावणः शुभां रुचिरदन्तोष्टीं पूर्णचन्द्रनिबाणनाम् आसीनां पर्णशालायां बाष्पशोक अभिपीडितां सा तां पद्मफलाक्षाक्षीं पीतकौशेयवासिनीम् अभ्यगच्छत वैदेही हृष्टचेता निशाचरः दृष्ट्वा कामशरविद्धः ब्रह्मघोषम् उदीरयन् अब्रवीत् प्रश्रितं वाक्यं रहिते राक्षसाधिपः तामुत्तमां त्रिलोकानां पद्महीनाम् इव श्रियं विभ्राजमानां वपुषा रावणः प्रशशंसः
रौप्यकाञ्चनवर्णाभे पीतकौशेयवासिनी कमलानां शुभां मालां पद्मिनीव च बिभ्रति ह्रीः श्रीः कीर्तिः शुभा लक्ष्मीः अप्सरा वा शुभानने भूतिः वा त्वम्बरारोहे रतिर्वा स्वैरचारिणी समाः शिखरिणः स्निग्धाः पाण्डुरादशनाः तव विशाले विमले नेत्रे रक्तान्ते कृष्णतारके विशालं जगनं पीनमूरु करिकरोपमौ एतौ उपचितौ वृत्तौ संहतौ प्रगल्भितौ पीनोन्नतं मुखौ कान्तौ स्निग्धतालफलोपमौ मणिप्रवेक आभरणौ रुचिरौ ते पयोदरौ चारुस्मिते चारुदती चारुनेत्रे विलासिनी मनोहरसि मे रामे नदी कूलम् इव अम्बसा करान्तमितमद्यासि सुकेशे संहतस्थनी नैव देवी न गन्धर्वी न यक्षी न च किन्नरी न एवं रूपा मया नारी दृष्टपूर्वा महीतले रूपम् अग्रियं च लोकेषु सौकुमार्यं वयश्च ते इह वासश्च कान्तारे चित्तम् उन्मत्तयन्ति मे सा प्रतिक्राम भद्रं ते न त्वं वस्तुम् इह अर्हसि राक्षसानामयं वासः घोराणां कामरूपिणां प्रासाद अग्राणि रम्याणि नगर उपवनानि च सम्पन्नानि सुगन्धीनि युक्तानि आचरितुं त्वया वरं माल्यं वरं गन्धं वरं वस्त्रं च शोभने भर्तारं च वरं मन्ये त्वद्युक्तम् असिते क्षणे का त्वं भवसि रुद्राणां मरुतां वा शुचिस्मिते वसूनां वा वरारोहे देवता प्रतिभासि मे न इह गच्छन्ति गन्धर्वाः न देवा न च किन्नराः राक्षसानामयं वासः कथं त्वम् इह आगता इह शाकामृगाः सिंहाः द्वीपी व्याघ्रमृगाः ऋक्षाः तरक्षवः कंकाः कथं तेभ्यः न बिभ्यसे मद अन्वितानां घोराणां कुञ्जराणां तरस्विनां कथम् एका महारण्ये न बिभेति वरानने का असि कस्य कुतश्च त्वं किं निमित्तं च दण्डकान् एकाचरसि कल्याणी घोरान् राक्षससेवितान् इति प्रशस्ता वैदेही रावणेन महात्मना द्विजातिवेषेण हि तं दृष्ट्वा रावणमागतं सर्वैः अतिथिसत्कारैः पूजयामास मैथिली उपानीय आसनं पूर्वं पाद्येन अभिनिमन्त्र्य च अब्रवीत् सिद्धम् इत्येव तदा तं सौम्यदर्शनं द्विजातिवेषेण समीक्ष्य मैथिली समागतं पात्रकुसुम्बधारिणम् आशक्यम् उद्वेष्टुमुपाय दर्शनात् न्यमन्त्रयत् ब्राह्मणवत् तथागतम् इयं मृषि ब्राह्मण कामम आस्यताम् इदं च पाद्यं प्रतिगृह्यतामिति इदं च सिद्धं वनजातमुत्तमं तदर्थम् अव्यग्रम् इह उपभुज्यताम् निमन्त्र्यमाणः प्रतिपूर्णभाषिणी नरेन्द्रपत्नीं प्रसवीक्ष्य मैथिली प्रसह्य तस्याः हरणे दृढं मनः समर्पयामास वदाय रावणः ततः सुवेशं मृगयागतं पतिं प्रतीक्षमाणा सह लक्ष्मणं तदा निरीक्षमाणा हरितं ददर्श तत् महत्वनं दैवतु रामलक्ष्मणौ इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 44 सर्गः सीतारामाभ्यां नमः 44 सर्गः रावणेन तु वैदेही तदा पृष्टा जिगीर्षुणा परिव्राजकरूपेण शशंस आत्मानमात्मना ब्राह्मणाश्च अतिथिश्चैव अनुक्तः हि शपेत माम् इति ध्यात्वा मुहूर्तं तु सीतावचनमब्रवीत् दुहिता जनकस्याहं मैथिलस्य महात्मनः सीता नाम्ना अस्मि भद्रं ते रामस्य महिषी प्रिया उषित्वा 12 समायिष्वाकूणां निवेशने भुञ्जानामानुषान् भोगान् सर्वकाम समृद्धिनी तत्र 13 वर्षे राजा अमन्त्रयत प्रभुः अभिषेचयितुं रामं समेतः राजमन्त्रिभिः तस्मिन् सम्भ्रियमाणे तु राघवस्य अभिषेचने कैकेयी नाम भर्तारं मम आर्या याचते वरं परिगृह्य तु कैकेयी श्वशुरं सुकृतेन मे मम प्रव्राजनं भर्तुः भरतस्य अभिषेचनं
द्वौ अयाचत भर्तारं सत्यसन्धं नृपोत्तमं न अद्य भोक्ष्ये न च स्वप्स्ये न पास्ये न कदाचन एष मे जीवितस्यान्तः रामः यद् अभिषिच्यते इति ब्रुवाणं कैकेयीं श्वशुरः मे स पार्थिवः आयाचत अर्थैः अन्वर्थैः न च याञ्छां चकार च सा मम भर्ता महातेजा वयसा 25 18 वर्षाणि मम जन्मनि गण्यते राम इति प्रथितः लोके सत्यवान् शीलवान् शुचिः विशालाक्षः महाबाहुः सर्वभूतहिते रतः कामार्थश्च महाराजः पिता दशरथः स्वयं कैकेय्याः प्रियकामार्थं तं रामं न अभ्यषेचयत् अभिषेकाय तु पितुः समीपं राममागतं कैकेयी मम भर्तारम् इति उवाच धृतं वचः तव पित्रा समाज्ञाम् आज्ञप्तं मम इदं शृणु राघव भरताय प्रदातव्यम् इदं राज्यम् अकण्टकं त्वया च तु खलु वस्तव्यं 9 वर्षाणि 5 च वने प्रव्रज काकुस्थ पितरं मोचय अनृतात् तथा इति उक्त्वा तां रामः कैकेयीम् अकुतोभयः चकार तद्वचः श्रुत्वा भर्ता मम दृढव्रतः दद्यात् न प्रतिगृह्णीयात् सत्यं ब्रूयात् न च अनृतम् एतद्ब्राह्मण स रामस्य व्रतं धृतम् अनुत्तमम् तस्य भ्राता तु वैमात्रः लक्ष्मणः नाम वीर्यवान् रामस्य पुरुषव्याघ्रः सहायः समरे अरिहा सभ्राता लक्ष्मणः नाम ब्रह्मचारी दृढव्रतः अन्वगच्छत् धनुष्पाणिः प्रव्रजन्तं मया सह जटितापसरूपेण मया सह अनुजः प्रविष्टः दण्डकारण्यं धर्मनित्यः दृढव्रतः ते वयं प्रच्युता राज्यात् कैकेय्यास्तु कृते 3 विचराम द्विजश्रेष्ठ वनं गम्भीरमोजसा समाश्वस मुहूर्तं तु शक्यं वस्तुमिह त्वया आगमिष्यति मे भर्ता वन्यम् आदाय पुष्कलं रुरुन् गोदान् वराहांश्च हत्वा आदाय आमिषं बहु सत्वं नाम च गोत्रं च कुलम् आचक्ष्व तत्त्वतः एकश्च दण्डकारण्ये किमर्थं चरसि द्विज एवं ब्रुवत्यां सीतायां रामपत्न्यां महाबलः प्रत्युवाच उत्तरं तीव्रं रावणः राक्षसाधिपकः येन वित्रासिता लोकाः स देव असुरमानुषाः अहं स रावणः नाम सीते रक्षो गणेश्वरः त्वां तु काञ्चनवर्णाभां दृष्ट्वा कौशेयवासिनी रतिं स्वकेषु दारेषु न अधिगच्छामि अनिन्दिते बह्वीनाम् उत्तमस्त्रीणाम् आहृतानाम् इतस्ततः सर्वासामेव भद्रं ते मम अग्रमहिषी भव लङ्का नाम समुद्रस्य मध्ये मम महापुरी सागरेण परिक्षिप्ता निविष्टा गिरिमूर्धनि तत्र सीते मया सार्धं वनेषु विचरिष्यसि न च अस्य वनवासस्य स्पृहयिष्यसि भामिनी पञ्चदास्यः सहस्राणि सर्व आभरणभूषिताः सीते परिचरिष्यन्ति भार्या भवसि मे यदि रावणेन एव मुक्ता तु कुपिता जनकात्मजा प्रत्युवाच अनवद्याङ्गी तम् अनादृत्य राक्षसं महागिरिमिव अकम्प्यं महेन्द्रसदृशं पथिं महोदधिम् इव अक्षोभ्यम् अहं रामम् अनुव्रता सर्वलक्षणसम्पन्नं न्यग्रोधपरिमण्डलं सत्यसन्धं महाभागम् अहं रामम् अनुव्रता महाबाहुं महापुरस्कं सिंहविक्रान्तगामिनं नृसिंहं सिंहसंकाशम् अहं रामम् अनुव्रता पूर्णचन्द्र आननं रामं राजवत्सं जितेन्द्रियं पृथुकीर्तिं महाबाहुम् अहं रामम् अनुव्रता त्वं पुनर्जम्बुकसिंही माम् इह इच्छसि दुर्लभां न अहं शक्या त्वया स्प्रष्टुम् आदित्यस्य प्रभायथा पादपान् काञ्चना नूनं बहून् पश्यसि मन्दभाक् राघवस्य प्रियां भार्यां यस्त्वम् इच्छसि राक्षस क्षुदितस्य च सिंहस्य मृगशत्रोः तरस्विनः आशीविषस्य वदनात् दंष्ट्राम् आदातुम् इच्छसि मन्दं पर्वतश्रेष्ठं पाणिना हर्तुमिच्छसि कालकूटं विषं पीत्वा स्वस्तिमान् गन्तुमिच्छसि अच्चिस्सु च प्रमृजसि जिह्वया लेडी च क्षुरं राघवस्य प्रियां भार्याम् अधिगन्तुं त्वम् इच्छसि अवसज्य शिलां कण्ठे समुद्रं तर्तुमिच्छसि
सूर्यश्चन्द्रमसौ च उभौ पाणिभ्यां कर्तुमिच्छसि यो रामस्य प्रियां भार्यां प्रदर्शयितुमिच्छसि अग्निं प्रज्वलितं दृष्ट्वा वस्त्रेण आहर्तुमिच्छसि कल्याणावृतां यो भार्यां रामस्य आहर्तुम् इच्छसि अयोमुखानां शूलानाम् अग्रे चरितुमिच्छसि रामस्य सदृशीं भार्यां यो अधिगन्तुं त्वम् इच्छसि यदन्तरं सिंहशृगालयोः वने यदन्तरं स्यन्दनिका समुद्रयोः सुर अग्रय संवीरकयोः यदन्तरं तदन्तरं दाशरथेः तव एव च यदन्तरं काञ्चन सीसलोहयोः यदन्तरं चन्दनवारिपङ्कयोः यदन्तरं हस्तिबिडालयोः वने तदन्तरं दाशरथेः तव एव च यदन्तरं वायसवैनतेयः यदन्तरं मद्गुमयूरयोः अपि यदन्तरं हंसकगृध्रयोः वने तदन्तरं दाशरथेः तव एव च तस्मिन् सहस्राक्षम् असमप्रभावे रामे स्थिते कार्मुकबाणपाणौ हृतापीते अहं न जरां गमिष्ये आज्यं यथा मक्षिकया अवगीर्णम् इतीव तद्वाक्यमदुष्टभावा सुदुष्टम् उक्त्वा रजनीचरं तं गात्रप्रकम्पाद्व्यथिता बभूव वात उद्धूता सा कदलीव तन्वी तां वेपमानामुपलक्ष्य सीतां स रावणः मृत्युसमप्रभावः कुलं बलं नाम च कर्म च आत्मनः सम् आचचक्षे भयकारणार्थम् इति श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे 47 सर्गः सीतारामाभ्यां नमः 48 सर्गः एवं ब्रुवत्यां सीतायां संरब्धः परुषं वचः ललाटे भृकुटिं कृत्वा रावणः प्रत्युवाचः भ्राता वैष्णवणस्याहं सापत्नः वरवर्णिनी रावणो नाम भद्रं ते दशग्रीवः प्रतापवान् यस्य देवाः सगन्धर्वाः पिशाच पथग उरगाः विद्रवन्ति सदा भीताः मृत्योः इव सदा प्रजाः येन वैश्रवणः भ्राता वैमात्रः कारणान्तरे द्वन्द्वम् आसादितः क्रोधात् रणे विक्रम्य निर्जितः मद्भयार्थः परित्यज्य स्वम् अधिष्ठानं रुद्धिमत् कैलासं पर्वतश्रेष्ठम् अद्यास्ते नरवाहनः यस्य तत्पुष्पकं नाम विमानं कामगं शुभम् वीर्यात् आवर्जितं भद्रे यामि विहायसं मम सञ्जातरोषस्य मुखं दृष्ट्वा एव मैथिली विद्रवन्ति परित्रस्ताः सुराः शक्रपुरोगमाः यत्र तिष्ठामि अहं तत्र मारुतः वातिशङ्कितः तीव्रांशुः शिशिरांशुश्च भयात् सम्पद्यते दिवि निष्कम्पपत्राः तरवः नद्यश्च स्थिमित उदकाः भवन्ति यत्र तत्र अहं तिष्ठामि च चरामि च मम पारे समुद्रस्य लङ्का नाम पुरी शुभा सम्पूर्णा राक्षसैः घोरैः यथा इन्द्रस्य अमरावती प्राकारेण परिक्षिप्ता पाण्डुरेण विराजिता हेमकक्ष्या पुरी रम्या वैडूर्यमयतोरणा हस्ति अश्वरथसंवादा तूर्यनादविनादिता सर्वकामफले वृक्षैः संकुल उद्यानभूषिता तत्र त्वं वस हे सीते राजपुत्री मया सह न तरिष्यसि नारीणां मानुषीणां मनस्विनी भुञ्जानां मानुषान् भोगान् दिव्यां शवरवर्णिनी न स्मरिष्यसि रामस्य मानुषस्य गत आयुषः तापयित्वा प्रियं पुत्रं राज्ये दशरथः नृपः मन्दवीर्यः ततो ज्येष्ठः सुतः प्रस्थापितः वनं तेन किं भ्रष्टराज्येन रामेण गतचेतसा करिष्यसि विशालाक्षी तापसेन तपस्विना रक्ष राक्षसभर्तारं कामय स्वयम् आगतं न मन्मथः शर आविष्टं प्रत्याख्यातुं त्वम् अर्हसि प्रत्याख्याय हि मां भीरु पश्चात्तापं गमिष्यसि चरणेन अभिहत्या इव पुरूरवसम् ऊर्वशी अङ्गुल्यान समो रामः मम युद्धे च स मानुषः तव भाग्येन सम्प्राप्तः
भजस्व वरवर्णिनी एवमुक्त्वा तु वैदेही क्रुद्धा संरक्तलोचना अब्रवीत् परुषं वाक्यं रहिते राक्षसाधिपं कथं वैश्रवणं देवं सर्वदेव नमस्कृतं भ्रातारं व्यपदिश्य त्वम् अशुभं कर्तुमिच्छसि अवश्यं विनशिष्यन्ति सर्वे रावणराक्षसाः येषां त्वं कर्कशः राजा दुर्बुद्धिः अजितेन्द्रियः अपकृत्य शचीं भार्यां शक्यम् इन्द्रस्य जीवितुं न हि रामस्य भार्या माम् आनीय स्वस्तिमान् भवेत् जीवेच्चिरं वज्रधरस्य पश्चात् शचीं प्रदृश्य अप्रतिरूपरूपां न मादृशीं राक्षस दर्शयित्वा पीत अमृतस्य अपि तव अस्ति मोक्षः। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 48 सर्गः। सीतारामाभ्यां नमः। 49 सर्गः। सीताया वचनं श्रुत्वा दशग्रीवः प्रतापवान् हस्ते हस्तं समाहत्य चकार सुमहद्वपुः स मैथिलीं पुनर्वाक्यं बभाषे वाक्यकोविदः न उन्मत्तया श्रुतौ मन्ये मम वीर्यपराक्रमौ उद्वहेयं भुजाभ्यां तु मेदिनीम् अम्बरे स्थितः आपिबेयं समुद्रं च मृत्युं हन्यां रणे स्थितः अर्कं तुद्यां शरैः तीक्ष्णैः विबिन्द्यां हि महीतलं कामरूपेण उन्मत्ते पश्य मां कामरूपिणम् एवमुक्तवतः तस्य रावणस्य शिखिप्रभे क्रुद्धस्य हरिपर्यन्ते रक्ते नेत्रे बभूवतुः सद्यः सौम्यं परित्यज्य तीक्ष्णरूपं स रावणः स्वं रूपं कालरूपाभं भेजे वैष्णव अनुजः संरक्तनयनः श्रीमान् तप्तकाञ्चनभूषणः क्रोधेन महताविष्टः नीलजीमूतसन्निभः दशास्यः 20 भुजः बभूव क्षणदाच्चरः स परिव्राजक छद्म महाकायः विहाय तत् प्रतिपेदे स्वकं रूपं रावणः राक्षसाधिपः रक्ताम्बरधरः तस्थौ स्त्रीरत्नं प्रेक्ष्य मैथिली स ताम् असितकेशान्तां भास्करस्य प्रभाम् इव वसन आभरण उपेता मैथिलीं रावणः अब्रवीत् त्रिश्लोकेषु विख्यातं यदि भर्तारम् इच्छसि मामाश्रय वरारोहे तव अहं सदृशः पतिः मां भजस्व विचिराय त्वम् अहं श्लाघ्यः पतिस्तव नैव च अहं क्वचित् भद्रे करिष्ये तव विप्रियं त्यज्यतां मानुषः भावः मयि भावः प्रणीयतां राज्याच्युतम् असिद्धार्थं रामं परिमितायुषं कैः गुणैः अनुरक्तासि मूढे पण्डितमानिनी यः श्रियः वचनात् राज्यं विहाय सुहृज्जनम् अस्मिन् व्याळ अनुचरिते वने वसति दुर्मतिः इत्युक्त्वा मैथिलीं वाक्यं प्रियार्कां प्रियवादिनी अभिगम्य सुदुष्टात्मा राक्षसः काममोहितः जग्राह रावणः सीतां बुधः के रोहिणीम् इव वामेन सीतां पद्माक्षीं मूर्धजेषु करेणु सह ऊर्वो होतु दक्षिणेन एव परिजग्राह पाणिना तं दृष्ट्वा गिरिशृङ्गाभं तीक्ष्णदंष्ट्रं महाभुजं प्राद्रवन् मृत्युशङ्काशं भयार्ता वनदेवताः स च मायामयः दिव्यः करयुक्तः करस्वनः प्रत्यदृश्यत हेमाङ्गः रावणस्य महारथः ततस्तां परुषैः वाक्यैः अभितर्ज्य महास्वनः अंखेन आधाय वैदेहीं रथमारोपयत्तदा सा गृहीतातिचुक्रोश रावणेन यशस्विनी राम इति सीता दुःखार्ता रामं दूरं गतं वने ताम् अकामां स कामार्तः पन्नगेन्द्रवधूमिव विचेष्टमानाम् आधाय उत्पपात अथ रावणः ततः सा राक्षसेन्द्रेण ह्रियमाणा विहाय सा भृशं चुक्रोशमत्था इव भ्रान्तचित्ता यथा आतुरा हा लक्ष्मण महाबाहो गुरुचित्तप्रसादक ह्रियमाणां न जानीषे रक्षसा कामरूपिणा जीवितं सुखमत्त अर्थं च धर्महेतोः परित्यजन् ह्रियमाणाम् अधर्मेण मां राघव न पश्यसि ननु नाम अवनीतानां विनेता असि परन्तप कथम् एवं विधं पापं न त्वं शाधीहि रावणं न तु सद्यः अवनीतस्य दृश्यते कर्मणः फलं कालः अपि भवति अत्र सस्यानाम् इव
पक्तये त्वं कर्म कृतवान् एतत् काल उपगतचेतनः जीवित अन्तकरं घोरं रामाद्व्यसनम् आप्नुहि हन्त इदानीं सकामातु कैकेयी बान्धवैः सह ह्रिया इयं धर्मकामस्य धर्मपत्नी यशस्विनः आमन्त्रये जनस्थाने कर्णिकारांश्च पुष्पितान् क्षिप्रं रामाय शंसध्वं सीतां हरति रावणः हंससारस्य सङ्गुष्टां वन्दे गोदावरीं नदीं क्षिप्रं रामाय शंस त्वं सीतां हरति रावणः दैवतानि च अन्यानि अस्मिन् वने विविधपादपे नमस्करोमि अहं तेभ्यः भर्तुः शंसतमां कृतां यानि कानिचिदपि अत्र सत्त्वानि विविधानि च सर्वाणि शरणं यामे मृगपक्षिण गणानि वै ह्रियमाणां प्रियां भर्तुः प्राणेभ्यः अपि गरीयसी विवशा ते हृदा सीता रावणेन इति शंसत विदित्वा तो महाबाहुको अमुत्रापि महाबलः आनेशति पराक्रम्य वैवस्वतः हृताम् अपि सा तदा करुणावाचः विलपन्ति सुदुःखिता वनस्पतिगतं गृध्रं ददर्श आयतलोचना सा तम् उद्वीच्य शुश्रोणि रावणस्य वशङ्गता सम् आक्रान्दत् भयपरा दुःख उपगतया गिरा जटायो पश्य मामार्य क्रियमाणम् अनाथवत् अनेन राक्षसेन्द्रेण अकरुणं पापकर्मणा न एष वारयितुं शक्यः त्वया क्रूरः निशाचरः सत्त्ववान् जितकाशी च स आयुधैश्चैव दुर्मतिः रामाय तु यदा तत्त्वं जटायो हरणं मम लक्ष्मणाय च तत्सर्वम् आख्यातव्यम् अशेषतः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 49 सर्गः सीतारामाभ्यां नमः। 50 सर्गः तं शब्दम् अवसुप्तस्तु जटायुः अथ शुश्रुवे निरैक्षत रावणं क्षिप्रं वैदेहीं च ददर्शसः ततः पर्वतशृङ्गाभः तीक्ष्णतुण्डः खगोत्तमः वनस्पतिगतः श्रीमान् व्याजहार शुभां गिरां दशग्रीव स्थितो धर्मे पुराणे सत्यसंशयः भ्रातः त्वं निन्दितं कर्म कर्तुं न अर्हसि साम्प्रतं जटायुर्नाम नाम्ना अहं गृध्रराजः महाबलः राजा सर्वस्य लोकस्य महेन्द्रवरुणोपमः लोकानां च हिते युक्तः रामः दशरथात्मजः तस्य एषा लोकनाथस्य धर्मपत्नी यशस्विनी सीता नाम वरारोहायां त्वं हर्तुमिह इच्छसि कथं राजा स्थितः धर्मे परदारान् परामृशेत् रक्षणीया विशेषेण राजदारा महाबल निवर्तय गतिं नीचां परदार अभिमर्शनात् न तत्समाचरेत् धीरः यत् परः अस्य विगर्ह्येत् यदा आत्मनः तथा अन्येषां दारारक्षा विमर्शनात् अर्थं वा यदि वा कामं शिष्टाः शास्त्रेषु अनागतं व्यवस्यन्ति अनुराजानं धर्म पौलस्त्यनन्दन राजा धर्मश्च कामश्च द्रव्याणां च उत्तमः निधिः धर्मं शुभं वा पापं वा राजमूलं प्रवर्तते पापस्वभावः चपलः कथं त्वं रक्षसां वरः ऐश्वर्यम् अभिसम्प्राप्तः विमानम् इव दुष्कृतिः कामस्वभावः यः सो असौ न शक्यः तं परिप्रमार्जितुं न हि दुष्टात्मनाम् आर्यम् अवसति आलये चिरम् आवसति आलये चिरं विषये वा पुरे वा ते यदा रामो महाबलः न अपराध्यति धर्मात्मा कथं तस्य अपराध्यसि यदि शूर्पणखा हेतोः जनस्थानगतः खरः अतिवृत्तः हतः पूर्वं रामेण क्लिष्टकर्मणा अत्र ब्रूहि यथा तत्त्वं को रामस्य व्यतिक्रमः यस्य त्वं लोकनाथस्य हृत्वा भार्यां गमिष्यसि क्षिप्रं विसृज वैदेहीं मा त्वां घोरेण चक्षुषा दहे दहनभूतेन वृत्रम् इन्द्र अशनिः यथा सर्पम् आशीविषं बुद्ध्वा वस्त्रान्ते न अवबुध्यसे ग्रीवायां प्रतिमुक्तं च कालपाशं न पश्यसि स बारः सौम्य भर्तव्यः यो नरं न अवसादयेत् तद् अन्नम् अपि भोक्तव्यं जीर्यते यद् अनामयं यत् कृत्वा न भवेत् धर्मः न कीर्तिः न यशो ध्रुवं
शरीरस्य भवेत् खेदः कः तत् कर्म सम् आचरेत्। 60 वर्षसहस्राणि जातस्य मम रावण पितृपैतामहं राज्यं यतावत् अनुतिष्ठतः वृद्धो अहं त्वं युवा धन्वी सरतः कवचीशरी न चापि आदाय कुशली वैदेही मे गमिष्यसि न शक्तः त्वं बलात् हर्तुं वैदेही मम पश्यतः हेतुभिः न्यायसंयुक्तैः ध्रुवां वेदश्रुतिम् इव युध्यस्व यदि शूरो असि मुहूर्तं तिष्ठ रावण शयिष्यसे हतः भूमौ यथा पूर्वं करः तथा असकृत्संयुगे येन निहता दैत्यदानवाः न चिरात् चिरवासाः त्वां रामः युधि वदिष्यति किं नो शक्यं मया कर्तुं गतौ दूरं नृपात्मजौ क्षिप्रं त्वं नश्यसे नीच तयोः भीतः न संशयः न हि मे जीवनस्य नयिष्यसि शुभाम् इमां सीतां कमलपत्राक्षीं रामस्य महिषीं प्रियाम् अवश्यं तु मया कार्यं प्रियं तस्य महात्मनः जीवितेनापि रामस्य तदा दशरथस्य च तिष्ठ तिष्ठ दशग्रीव मुहूर्तं पश्य रावण वृन्तादिव फलं त्वां तु पातयेयं रथोत्तमात् युद्ध आतिथ्यं प्रदास्यामि यथा प्राणं निशाचर। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 50 सर्गः। सीतारामाभ्यां नमः।